शंकर्षणाय नमः वासुदेवाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय आधोक्षजाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः ओम गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः श्री महागणाधिपतये नमः आवाहितो भवान् स्थापितो भवान् सन्निधानो भवान् सन्निरोधनो भवान् अवकण्ठितो भवान् चिरासनं कुरु प्रसीद प्रसीद प्रसीदः यामि सूर्यगन्धिदेवताभ्यो नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि कर्पूरवीतिकामोदासमाकसदिगन्धराय नमः सल्लापमानुर्य विनिर्मितगच्छते नमः मन्दस्मितप्रभापूरामध्यत्कामे च मानसाय अनाकलेशाद्रस्य विकसिविराधिकाय नमः कामे च मन्दमाङ्गल्य सूत्रशोभितगन्धराय नमः कनकाङ्गरकेयूरकमनीय भुजान्विताय रत्नग्रीवे चिन्तमुत्तापनान्विताय नमः कामे ఇప్పుడు అందరూ హార్ట్ మొక్కండి. హార్ట్ మొక్కిన తర్వాత తోరణాలు చేతికి తోరణం పెట్టుకోండి. సర్వమంగళ మంగళ్యే
सर्वमङ्गलदायिने सर्वसम्पत्करे शीघ्रं गौरी देवी नमोऽस्तुते इति स्तोत्रबन्धनमन्त्रतः सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलदायिने सर्वसम्पत्करे शीघ्रं गौरी देवी नमोऽस्तुते सर्वमङ्गल्ये सर्वमङ्गलदायिने सर्वसम्पत्करे गौरी देवी नमोऽस्तुते एवं सम्प्रज्ञा विज्ञात गौरी देवी तदैकिदं सदसभूतं विधायते गन्धाभिरभ्यज्ञा गौरे बलिगृह्णा गौरे वै सदा गौरे नारायणोत्तमा गौरी नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलदायिने सर्वसम्पत्करे शीघ्रकरोमि गौरी देवी नमोऽस्तुते इति स्तोत्रबन्धनमन्त्रतः देहि गौरी सदा आरोग्यं पुत्रपौत्रप्रवर्धनं तत्पादपद्मयुगलं पूजयामि हरप्रिये सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलदायिने सर्वसम्पत्करे शीघ्रकरोमि गौरे देवी नमोऽस्तुते देहि गौरी सदा आरोग्यं అందరూ చేతులు అక్షంతులు పువ్వులు తీసుకోండి అందరూ పూలు అమ్మవారికి
सर्वेश्वरी